ॐ अनन्ताय नमः ॐ वासुदेवाख्याय नमः ॐ तक्षकाय नमः ॐ विश्वतोमुखाय नमः ॐ कार्कोडकाय नमः ॐ महापद्माय नमः ॐ पद्माय नमः ॐ शाय नमः ॐ शिवप्रियाय नमः ृतराष्ट्राय नमः ॐ शङ्खपालाय नमः ॐ गुलिकाय नमः ॐ सर्पनायकाय नमः ॐ इष्टदायिने नमः ॐ नागराजाय नमः ॐ पुराणाय नमः ॐ पुरुषाय नमः ॐ अनघाय नमः ॐ विश्वरूपाय नमः ॐ महीधारिणे नमः ॐ कामदायिने नमः ॐ सुरार्चिताय नमः ॐ कुन्दप्रदाय नमः ॐ बहुशिरसे नमः ॐ दक्षाय नमः ॐ दामोदराय नमः ॐ अक्षराय नमः ॐ गणाधिपाय नमः ॐ महासेनाय नमः ॐ पुण्यमूर्तये नमः ॐ गणप्रियाय नमः ॐ वरप्रदाय नमः ॐ वायुभक्षाय नमः ॐ विश्वधारिणे नमः ॐ विहङ्गमाय नमः ॐ पुत्रप्रदाय नमः पुण्यरूपाय नमः ॐ पन्नगेशाय नमः ॐ विलेशाय नमः ॐ परमेष्ठिने नमः ॐ पशुपतये नमः ॐ भवनाशिने नमः ॐ बालप्रदाय नमः ॐ दामोदराय नमः ॐ दैत्यहन्त्रे नमः ॐ दयारूपाय नमः ॐ धनप्रदाय नमः ॐ मतिदायिने नमः ॐ महामायिने नमः ॐ मधुवैरिने नमः ॐ महोरगाय नमः ॐ भुजगेशाय नमः ॐ भीमरूपाय नमः ॐ यापहृते नमः ॐ शुक्लरूपाय नमः ॐ शुद्धदेहाय नमः ॐ शोकहारिणे नमः ॐ शुभप्रदायिने नमः ॐ सन्तानदायिने नमः ॐ सर्परूपाय नमः ॐ सर्पेशाय नमः ॐ सर्वदायिने नमः ॐ सरीशृपाय नमः ॐ लक्ष्मीकराय नमः ॐ लाभदायिने नमः ॐ लिताय नमः ॐ लक्ष्मणाकृतये नमः ॐ दयाराशये नमः ॐ दाशरथये नमः ॐ दैत्यहन्त्रे नमः माश्रयाय नमः ॐ रम्यरूपाय नमः ॐ रामभक्ताय नमः ॐ रणधीराय नमः ॐ रतिप्रदाय नमः ॐ सौमित्रये नमः ॐ सोमसङ्काशाय नमः ॐ सर्पराजाय नमः ॐ सतांप्रियाय नमः ॐ कर्बुराय नमः ॐ काम्यफलदाय नमः ॐ किरीटिने नमः ॐ किन्नरार्चिताय नमः ॐ पातालवासिने नमः ॐ पराय नमः ॐ हणामण्डलमण्डिताय नमः ॐ बाहुलेयाय नमः ॐ भक्तिनिधये नमः ॐ भूमिधारिणे नमः ॐ भवप्रियाय नमः ॐ नारायणाय नमः ॐ नागराजाय नमः ॐ नानारूपाय नमः ॐ नादप्रियाय नमः ॐ काकोदराय नमः ॐ काम्यरूपाय नमः ॐ कल्याणाय नमः ॐ कामिदार्थदायिने नमः ॐ हतासुराय नमः ॐ हल्यहीनाय नमः ॐ हर्षदाय नमः ॐ हरभूषणाय नमः ॐ जगदादये नमः ॐ जराहीनाय नमः ॐ जातिशून्याय नमः ॐ जगन्मयाय नमः ॐ वन्द्यात्मदोषशमनाय नमः ॐ पुत्रपौत्रफलप्रदाय नमः इति श्रीनागराज अष्टोत्तरशतनामावणी सम्पूर्णम्